मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अस्माभिः कुगतिप्रादयः इति सूत्रम् एतावत्पर्यन्तं दृष्टं। तत्र कुगतिप्रादयः इति सूत्रे गति इति आगतं। गतिसंज्ञकं समर्थेन सह समस्यते इति तत्र अर्थः। गतिसमासानन्तरम् गतिसंज्ञा विधायकानि बहूनि सूत्राणि अस्माभिः अवलोक्य गतिसंज्ञा विधायकानि सूत्राणि अवलोक्य गतिसंज्ञायां समासः तत्र स्वीकृतः। इदानीं वयम् उपपदमतिङ् इति सूत्रेण उपपदसमासः विधीयते। तादृश उपपदसमासं पश्यामः। ततः प्राक् उपपदसंज्ञाविधायकं सूत्रं किम् इति जिज्ञासायां तत्रोपपदं सप्तमेस्थम् इत्याह। तत्र उपपदं सप्तमेस्थम् इति पदच्छेदः त्रिपदं सूत्रम्। तत्र इति तत् इति शब्दस्य सप्तम्यास्त्रल् इत्यनेन त्रल् प्रत्यये तत्र इति सप्तम्यन्तम् अव्ययं पदम्। उपपदम् इति विधीयमानं प्रथमा विभक्ति एकवचनम्। अनेन सूत्रेण उपपदसंज्ञा विधीयते। सप्तमीस्थम् इत्यपि प्रथमा विभक्ति एकवचनं। सप्तम्यां तिष्ठति इति सप्तमीस्थं प्रथमा विभक्ति एकवचनं। एवञ्च सूत्रार्थः सप्तम्यन्ते पदे कर्मण्यण इत्यादौ वाच्यत्वेन स्थितं कुम्भादि तद्वाचकं पदम् उपपदसंज्ञं स्यात्। तस्मिंश्च सत्येव वक्ष्यमाणः प्रत्ययः स्यात् इति। उदाहरणं कुम्भकारः। एतत् सूत्रम् अस्माभिः सम्यक् अवगन्तव्यं। बहुत्र एतत् सूत्रम् आगच्छति। सप्तम्यन्ते पदे कर्मण्यण इत्यादौ वाच्यत्वेन स्थितम् एवं वयं साक्षात् पश्यामश्चेत् अस्य सूत्रस्य एतत् सूत्रार्थम् अवगन्तुं न शक्नुमः। अतः किञ्चित् विस्तृतव्याख्यानम् अपेक्षितम्। किमस्ति कृत्प्रकरणे कर्मण्यण आतोनुपसर्गे कः सुपिस्थः इति एवम् अनेकानि सूत्राणि सन्ति। तत्र सर्वत्रापि सप्तमी विभक्तिः श्रूयते। यथा कर्मणि अण् इत्यत्र कर्मन् इति शब्दस्य सप्तमी विभक्ति एकवचनम्। आतोनुपसर्गे कः इति सूत्रे आतः अनुपसर्गे कः अनुपसर्गे इति सप्तमी विभक्ति एकवचनं। सुपि स्थः इति सूत्रे सुपि इति सप्तमी विभक्ति एकवचनम्। अतः सप्तम्यन्ते पदे सूत्रे धातोः इति अधिकृत्य यत्र सूत्रमस्ति तत्र सूत्रे यदि सप्तम्यन्तमस्ति कर्मण्यण इत्यत्र कर्मणि आतो अनुपसर्गे कः इत्यत्र अनुपसर्गे इति सुपि स्थः इत्यत्र सुपि इति कर्मण्यण इत्यादौ आदिपदेन आतोनुपसर्गे कः सुपि स्थः इत्यादीनि सूत्राणि स्वीकर्तव्यानि। वाच्यत्वेन स्थितं कुम्भादि कर्मणि इत्यनेन तद्वाचकम् उदाहरणे यद् अस्ति तस्य तद्वाचकं यत् पदमस्ति तस्य उपपदमिति संज्ञा भवति। तथा अस्ति चेदेव वक्ष्यमाणः प्रत्ययः भवति। कुम्भकारः इत्यत्र पश्यतु। कुम्भं करोति इति लौकिकविग्रहवाक्यम् अस्माभिः उच्यते। कुम्भ ङस् कृ एवं स्थिते कर्मण्यण कर्म उपपदम्। अत्र कर्म ङस् इति वक्तव्यं। कर्तृकर्मणोः कृति इति एकं सूत्रमस्ति कारकप्रकरणे। तेन अस्य यद्यपि कुम्भं करोति कुम्भम् इति कर्म वर्तते लौकिकविग्रहवाक्ये, अलौकिकविग्रहवाक्यं तु कुम्भाङस् कृ इत्येव वक्तव्यं। तत्र कर्तृकर्मणोः कृति इत्यनेन षष्ठी विभक्तिः प्राप्ता। कुम्भं करोति इत्यत्र तिङ् अस्ति, अतः द्वितीया भवति। इदानीं कर्तृकर्मणोः कृति इत्यनेन षष्ठी विभक्तिः कुम्भाङस् कृ इति। अत्र पश्यतु। कर्मण्यण कर्म उपपदे धातुः अण् स्यात्। कुम्भं करोति इत्यत्र कुम्भम् इति कर्म उपपदमस्ति। तत्र कर्मण्यण कर्मणि इति सूत्रं कर्मण्यण इति सूत्रं तत्र कर्मणि इति सप्तम्यन्तं
तद्वाचकं पदं प्रकृत उदाहरणे कुम्भकारः इत्यत्र कुम्भ इति वर्तते। कुम्भं करोति, कुम्भ इति कर्मवाचकं पदम्। अतः कुम्भ इत्यस्य तत्रोपपदं सप्तमीस्थम् इति सूत्रेण उपपदसंज्ञा विधीयते। उपपदसंज्ञायां सत्याम् उपपदम् अतिङ् इति सूत्रम् आरभ्यते। तर्हि उपपदमतिङ् इति सूत्रस्य विवरणं वयमिदानीं पश्यामः। उपपदम् अतिङ् इति पदच्छेदः द्विपदं सूत्रम्। उपपदम् इति प्रथमा विभक्ति एकवचनम्, अतिङ् इत्यपि प्रथमा विभक्ति एकवचनं। न तिङ् अतिङ्, तिङ् नाम प्रत्याहारः, तिप्तष्टि नाम सर्वे तिङन्ताः गृह्यन्ते तिङ् इत्यनेन। अतिङ् इत्युक्ते तिङन्तभिन्नं गृह्यते। उपपदम् अतिङ्, न तिङ् अतिङ् न इति सूत्रेण नै तत्पुरुषसमासः। सुबामन्तरिते पराङ्गवत्स्वरे इति सूत्रात् सुप् इति अनुवर्तते। समर्थः पदविधिः इति सूत्रात् समर्थः इति प्रथमान्तं तृतीयान्ततया विपरिणमय अनुवर्तते समर्थेन इति। एवञ्च सुप् इत्युक्ते प्रत्ययः, प्रत्ययग्रहणपरिभाषया तदन्तं गृह्यते। प्रत्ययग्रहणे यस्मात् सवितः तदादेः तदन्तस्य ग्रहणमिति परिभाषया। एवञ्च उपपदं सुबन्तं समर्थेन नित्यं समस्यते इति। अतिङ् इति किमर्थं वक्तव्यम्? पूर्वसूत्रात् सुप् इति अनुवर्तते। उपपदं सुबन्तं सः सुपा इति सूत्रात् सुपा इति अनुवर्तते। सुबन्तं तिङन्तं सुबन्तेन सह समस्यते। एवं सिद्धे सुबन्तेन इति उक्तत्वात् तिङन्तं कदापि सुबन्तं न भवति। अतः सुबन्तं सुबन्तेन सह समस्यते, तिङन्तेन कदापि समासः न भवति। एवं सिद्धे अतिङ्ग्रहणं किमर्थम् इति उच्यते। अतिङन्तश्च अयं समासः इति। अस्य सूत्रस्य उदाहरणं कुम्भकारः। पश्यामः तर्हि। कुम्भकारः इत्यत्र कुम्भं करोति इति लौकिकविग्रहवाक्यं, कुम्भ ङस् कार इति अलौकिकविग्रहवाक्यम्। एवमेव वक्तव्यं। कुम्भ अम् इति न वक्तव्यम्। अत्र कर्तृकर्मणोः कृति इति सूत्रेण षष्ठीविभक्तिः विधीयते। कुम्भ ङस् कार इत्यवस्थायाम् उपपदमतिङ्, उपपदं सुबन्तम्, उपपदसंज्ञा तत्रोपपदं सप्तमीस्थम् इत्यनेन कुम्भङस् इत्यस्य उपपदसंज्ञा वर्तते। उपपदं समर्थेन सह समस्यते। कार इति समर्थः, अतः तेन समासे सुपो धातु इत्यनेन सुभ्लुकि कुम्भकार इति जातं। विशिष्टात् कृत्तद्धितसमासाश्च समासत्वात् कृदन्तत्वाद् वा कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञायां सुबुत्पत्तौ ऋत्वे विसर्गे कुम्भकारः इति। अत्र इदानीं पश्यतु भवान्। उपपदं सुबन्तं समर्थेन सह समस्यते इति उच्यते। अत्र अतिङ् इति उक्तत्वात् सुप् इति नानुवर्तते। अन्यथा सुप् ग्रहणम् अनुवर्तेत। सुप् ग्रहणम् अनुवर्तते चेत् उपपदं सुबन्तं सुबन्तेन सह समस्यते इति अर्थः स्यात्। प्रकृते कुम्भङस्कार इत्यत्र कुम्भङस् इति सुबन्तं, कार इति सुबन्तं नास्ति। अत्र स्पष्टम् अवगन्तव्यं। कार इति सुबन्तं नास्ति, अतः अत्र समासः न स्यात्। अतः अतिङ् इति वक्तव्यम्। अतिङ् इति उच्यते चेत् अत्र किं भवति? सुप् इति नानुवर्तते इति ज्ञाप्यते। तेन एतत् तिङन्तं नास्ति, सुबन्तं समर्थेन, कार इति समर्थः, अतः समासे कुम्भकारः इति रूपं सिद्ध्यति। इदानीम् अत्र दलकृत्ये किञ्चित् अस्माभिः अवलोकनीयमस्ति। अतिङ् किं मा भवान् भूत् इति वर्तते। भूधातोः लुङ्लकारे प्रथमपुरुष एकवचने अभूत् इति रूपं भवति लुङ्लकारे। अत्र माङि लुङ् इति एकं सूत्रमस्ति। माङ् इत्यस्य सप्तमी विभक्ति एकवचनं माङि इति। माङि सप्तमी अस्ति, अतः तत्रोपपदं सप्तमीस्थं माङि इति उपपदं। तद् सूत्रं माङि लुङ् इति। तत्र माङि इति सप्तम्यन्तं, तद्बोधकं पदं माङ् इति भवति। यथा कर्मण्यण् इति सूत्रे कर्मणि इति सप्तम्यन्तं, तद्वाचकं पदं कुम्भम् इति कर्म आसीत्, तद्वत् प्रकृतेपि माङि इति सप्तम्यन्तं, तद्वाचकं पदं माङ् इति। अतः तत्र माङ् अनुङकारस्य हलन्त्यं तस्य लोपः मा इति अवशिष्यते। माङि उपपदे धातोः लुङ् भवति। लुङ् भवति चेत् मा भवान् भूत् इति अस्ति।
अतिङ्ग्रहणं ज्ञापयति सुपा इत्येतन् नेह अनुवर्तते। यदि अतिङ् इति नास्ति, अत्र भूत् इति तिङन्तमस्ति, अतः मा भूत् इत्यत्र समासे मा भूत् इति स्यात्। अत्र नमाङ् योगे अटाटो नस्तः इति लुङ्लङ् षुडुदात्तः इत्यनेन अडागमः न भवति। अत्र समासः स्यात् मा भूत् इत्यत्र, अतः अतिङ् इति वक्तव्यम्। एतत्तु तिङ् अस्ति, लुङ्लकारः अस्ति, अतः लुङ्लकारः अस्ति इति कृत्वा अत्र अतिङ् इति उक्तत्वात् समासः न भवति। ननु सुपा इति अनुवर्तते, अतः सुबन्तं सुबन्तेन समस्यते। एतत्तु तिङन्तमस्ति खलु, अतः समासः अतिङ् इति न उच्यते चेदपि समासः न भवति इति चेत् अत्र अतिङ्ग्रहणमेव ज्ञापयति, सुपा इत्येतन् नेह अनुवर्तते इति। सुपा इति अत्र नानुवर्तते इति ज्ञापनार्थमपि अतिङ्ग्रहणम् अपेक्षितम्। अपि च अष्टाध्याय्यां सूत्रक्रमः एवं वर्तते, कुगतिप्रादेयः उपपदमतिङ् इति। उपपदमतिङ् इत्यस्मात् पूर्वं सूत्रं कुगतिप्रादेयः, अतः पूर्वसूत्रेपि इत्यत्र कुगतिप्रादेयः इति सूत्रेपि गतिग्रहणं पृथक् कृत्य कुगतिप्रादेयः, कु गति प्रादेयः, गतिग्रहणं सपरेट् पृथक् कृत्वा अतिङ्ग्रहणे अग्रहणं तत्र अपकृष्यते। अतिङ्ग्रहणं तत्र अत्र अतिङ्ग्रहणम् इति स्यात्, पृथक् कृत्य अतिङ्ग्रहणं कुगतिप्रादेयः उपपदमतिङ्। उपपदमतिङ् इति सूत्रात् पूर्वसूत्रे कुगतिप्रादेयः इत्यत्र गति इत्यत्र अतिङ्ग्रहणम् अपकृष्यते। पश्यतु, पूर्वसूत्रात् उत्तरसूत्रे पदम् आगच्छति चेत् अनुवृत्तिः इति, उत्तरसूत्रात् यदि पूर्वसूत्रं पदं गच्छति तदानीम् अपकर्षः इति व्यवहारः वर्तते। एवञ्च एवमस्ति कुगतिप्रादेयः उपपदमतिङ्। अस्मात् उपपदमतिङ् इति सूत्रात् कुगतिप्रादेयः इति सूत्रे गति इत्यत्र अतिङ्ग्रहणम् अपकृष्यते, तत्रापि सुपा इति निवृत्तम्। अत एव कुगतिप्रादेयः इत्यत्र गतिसंज्ञकं समर्थेन सह समस्यते इति अस्माभिः पूर्वं पाठितं वर्तते, न तु गतिसंज्ञकं सुबन्तेन सह समस्यते इति। तथा च गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक्सुबुत्पत्तेः इति सिद्धम् इति परिभाषा सिद्धा। गतिकारकोपपदानां कृद्भिः कृदन्तैः सह गतिकारकोपदानां कृद्भिः सह समासवचनं सुबुत्पत्तेः प्राक्, तेन व्याघ्रि अश्वक्रीति कच्छपि इति सिद्ध्यति। पृथक् वयम् एकैकं रूपं पश्यामः। व्याघ्रि इत्यत्र व्याजिघ्रति इति लौकिकविग्रहवाक्ये व्याघ्रि इति रूपम्। अत्र पश्यतु, वि आङ् इति उपसर्गद्वयपूर्वक घ्रा गन्धोपादाने इति धातुः स्वीक्रियते। वि सु आङ् सु घ्रा इति स्थिते आतश्चोपसर्गे इति एकं सूत्रमस्ति। आदन्तात् धातोः क प्रत्ययः तेन विधीयते। क इत्यत्र ककारस्य लशक्वतद्धिते अ इति अवशिष्यते। वि सु आ सु घ्रा अ इति स्थिते अयम् अप्रत्ययः कित्, अतः आतो लोप इति च इत्यनेन धातोः आकारस्य लोपः। वि सु आ सु घृ अ इति जातम्। इदानीम् एवं स्थिते कुगतिप्रादेयः इति सूत्रेण गतिसमासः भवति। विसु आसु घ्र इत्यवस्थायां घ्र इत्येतत् विसु इत्यनेन समस्यते, आसु इत्यनेन समस्यते। आसु घ्र गतिसंज्ञकं समर्थेन सह समस्यते। अत्र सुबन्तमिति नास्ति, आघ्र। इदानीं सुपो धातु प्रातिपदिकयोः इत्यनेन अस्य सुपः लुक्, आघ्र इति जातम्। पुनः आघ्र विसु इत्येतत् गतिसंज्ञकम् आघ्र इति समर्थेन सह समस्यते समासे। अत्र पश्यतु, वि इत्येतत् विसु इति समर्थं, विसु इत्येतत् गतिसंज्ञकम् आघ्र इति समर्थेन सह समस्यते समासे। सुपो धातु इति सुब्लुकि वि आघ्र इति जातम्। इको इणचित्यनेन इणादेशे व्याघ्र व्याघ्र इति। इदानीं समासत्वात् अत्र गतिसंज्ञायाः इदमुदाहरणं। कृत्तद् समासत्वात् कृदन्तत्वाच्च कृत्तद्धितसमासाश्च इत्यनेन गतिसमासः, गतिसमासे
जातेरस्त्रिविषयातयोपधात् व्याघ्र इति जातिवाच्य जातिलक्षणं किमिति स्त्रीप्रत्ययप्रकरणे अस्माभिः उक्तमस्ति। आकृतिग्रहणा जातिः लिङ्गानां च न सर्वभाक् सकृदाख्यातनिर्ग्राह्या गोत्रञ्च चरणैः सह इति। एवञ्च ङीषि अनुबन्धलोपे व्याघ्र इति जाते यचि भम् इति सूत्रेण व्याघ्र इत्यस्य बसंज्ञायां यस्य इति च भस्य इवर्णावरणस्य लोपः स्यात् ईकारे तद्धिते च परे इति अकारस्य लोपे व्याघ्र इ। इदानीं सो व्याघ्री सोवजस् इति सुप्रत्यये हल्ङ्याभ्यो दीर्घासुते पृक्तं हल् इति सूत्रेण सुपः लोपे व्याघ्री इति रूपं सिद्ध्यति। इदानीं पश्यतु गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक्सुबुत्पत्तेः इति अतिङ्ग्रहणेन ज्ञापिता परिभाषा। यदि एषा परिभाषा न स्वीक्रियते गतिकारकोपपदानां गतिः कृद्भिः सह समासवचनं सुबुत्पत्तेः प्राक्। अत्र एवं वर्तते। इदानीं वि आ घ्र इत्यत्र आदौ घ्र इत्यस्मात् सुबुत्पत्तिः भवतु कृदन्तत्वात् विसु आसु घ्रसु इति भवति। इदानीं द्रव्यलिङ्गसङ्ख्याकारकाणां क्रमिकोत्पत्तिः इति कश्चन न्यायः वर्तते। आदौ द्रव्यं भवति, द्रव्यं नाम जातिः, तदनन्तरं व्यक्तेः भानं, तदनन्तरं लिङ्गभानं, पुल्लिङ्गे वा स्त्रीलिङ्गे वा नपुंसकलिङ्गे वा इति, तदनन्तरं सङ्ख्यायाः भानम्। एवञ्च प्रकृते वि सु आसु घ्र इत्यवस्थायां घ्र इत्यस्मात् सुविभक्तिः कर्तुं न शक्यते। कुतः इत्युक्ते ततः प्राक् लिङ्गबोधकप्रत्ययः अपेक्षितः। लिङ्गबोधकप्रत्ययः प्रकृते स्त्रीलिङ्गे इदम् उदाहरणम् अपेक्षितं व्याघ्री इति। तदानीं घ्र इत्यत्र जातेरस्त्रिविषयातयोपधात् इति सूत्रं न प्रवर्तते। कुतः इत्युक्ते घ्र इति न जातिवाची, घ्र इति न जातिवाची, अतः ङीष् न भवति। अतः अजाद्यतष्टाप् इत्यनेन आदौ टाप् प्रत्ययः कर्तव्यः। टाप् प्रत्ययः क्रियते चेत् विसु आसु घ्रा सु इति जातम्। इदानीं कुगति इत्यनेन समासे सुब्लुकि वि आ घ्रा व्याघ्रा इति जातम्। इदानीं जातेरस्त्रिविषयातयोपधात् इति सूत्रं न प्रवर्तते। कुतः इत्युक्ते जातेरस्त्रिविषयातयोपधात् इति सूत्रे अजाद्यतष्टाप् इति सूत्रात् अतः इति अनुवर्तते। अदन्तात् ह्रस्व अकारान्तादेव ङीष् प्रत्ययः विधीयते। प्रकृते तु आकारान्तमस्ति व्याघ्रा इति। अतः उपपदमतिङ् इति सूत्रात् अतिङ्ग्रहणं कुगति इत्यत्र अपकृष्यते। एवञ्च अतिङ् इति पदात् अत्र सुप् इति नानुवर्तते इति ज्ञाप्यते। तेन गतिसंज्ञकं समर्थ्येन सह समस्यते इति सिद्ध्यति। अत एव गतिकारकोपपदानां कृद्भिः सह समासवचनं सुबुत्पत्तेः प्राक् इति। अतः गतिसंज्ञकं समर्थ्येन सह समस्यते इति वक्तव्यं। समर्थ्येन सह वक्तते, समर्थ्येन सह समस्यते इति उच्यते चेत् पश्यतु विसु आसु घ्र इति समर्थः वर्तते। आसु घ्र इत्यत्र आदौ समासः, तदनन्तरम् आघ्र इत्यस्य वि इत्यनेन समासः, अथवा वि इति गतिसंज्ञकम् आघ्र इत्यनेन समस्यते समर्थेन व्याघ्र इति जातम्। इदानीं व्याघ्र इति जातिवाची अदन्तमस्ति। अतः जातेरस्त्रिविषयातयोपधात् इति सूत्रेण ङीषि व्याघ्री इति रूपं सिद्ध्यति। गतिसंज्ञायाः इदम् उदाहरणं। कारकस्य उदाहरणं किं भवितुमर्हति इति चेत् अश्वक्रीति इति ग्रहाण। अश्वक्रीति इत्यत्र अश्वेन क्रीता इति लौकिकविग्रहवाक्यम्। अश्वक्रीति इति रूपम् इदानीं साधनीयम्। अश्वटाक्रीत इति स्थिते कर्तृकरणे कृताबहुलं सूत्रमस्माभिः अधीतं। कर्तृकरणे च तृतीया कृदन्तेन बहुलं प्राग्वत् इति। कर्तृकरणे च तृतीया कृदन्तेन प्राग्वत्। अत्र अश्वटा इति कर्तरि अस्ति, क्रीत इति कृदन्तमस्ति, अतः समासे सुपोधातुप्रातिपदिकयोः इति सुब्लुकि। अश्वक्रीता इति जाते कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञायां क्रीतात् करणपूर्वात्, क्रीतान्तात् करणपूर्वात्। अत्र करणपूर्वमस्ति, करणे तृतीया, कर्तरि इति मया उक्तं, करणे तृतीया, करणपूर्वपदं क्रीतान्तात् प्रातिपदिका, क्रीतान्तात् अदन्तात् ङीषि स्यात् इति ङीषि
अश्वक्रीता ङेश अनुबन्धलोपे अश्वक्रीता इ बसंज्ञायाम् यस्येति च इति अकारलोपे अश्वक्रीता इ अश्वक्रीति सु ततः ङादिना लोपे अश्वक्रीति इति रूपम्। इदानीम् अत्र पश्यतु अश्वटाक्रीता इति स्थिते अश्वटा इति सुबन्तं सुबन्तेन सह समस्यते इति यदि अत्र उच्यते तर्हि क्रीता सु इति वक्तव्यम्। समासानन्तरम् अश्वक्रीता इति स्थिते इदानीम् अत्र आदौ किं भवति द्रव्यलिङ्गसंख्याकारकाणां क्रमिकोत्पत्तिः इति लिङ्गबोधकप्रत्ययात् प्राक् सुप् संख्याबोधकप्रत्ययः स्यात्। सु द्रव्यलिङ्ग आदौ लिङ्गबोधकप्रत्ययः स्यात् संख्याबोधकप्रत्ययात् प्राक् लिङ्गबोधकप्रत्ययः स्यात्। लिङ्गबोधकप्रत्ययः भवति चेत् आदौ अत्र टाप् भवति अश्वटाक्रीता टाप् सु एवं सवर्णदीर्घे क्रीता इति भवति अश्वक्रीता इति जातम्। इदानीम् अश्वक्रीता इति स्थिते किं भवति क्रीतात् करणपूर्वात् इति सूत्रेपि अजाद्यतष्टाप् इति सूत्रात् अतः इति अनुवर्तते। ह्रस्वान्त अकाराभावात् ङीष् प्रत्ययः न भवति। अतः अतिङ् ग्रहणात् गतिकारक कारक उपपदेपि कारकोपपदे गतिकारकोपपदानां गति कारके कारके विद्यमानं समर्थेन सह समस्यते। कारके विद्यमानं सुबन्तं कारकसंज्ञायां विद्यमाने सुबन्तं समर्थेन सह समस्यते। तथा उच्यते चेत् सुबन्तेन इति न अश्वटाक्रीता क्रीत इति समर्थः वर्तते। अतः तेन समासे सुब्लुकि अश्वक्रीता इति जातम्। इदानीं क्रीता इति अन्तम् अग्रे अस्ति कर्णपूर्वपदमस्ति अश्व इति अतः टाप् प्राप्तः तदपवादतया क्रीतात् कर्णपूर्वात् इत्यनेन ङीषि अश्वक्रीति इति रूपं सिद्ध्यति। गतिकारक उपपदस्य उदाहरणं कच्छपि इति। कच्छपि इत्यत्र कच्छः नाम तीरं तेन अथवा तस्मिन् वा पिबति पिबहि इति जातं पिबति इति भवेत्। तत् कच्छेन पिबति अथवा कच्छे पिबति इति लौकिकविग्रहवाक्ये कच्छपि इति। कच्छ ङि पा सुपिस्थः सुपि इति सप्तमी अतः तत्रोपपदं सप्तमीस्थम् इत्यनेन सुपि इत्यनेन सप्तम्यन्ते विद्यमानं पदं गृह्यते। कच्छाङि इति सप्तम्यन्ते वर्तते। तेन क प्रत्यय अनुबन्धलोपे अ इति अवशिष्यते। आतो लोपेटि च इत्यनेन अलोपे कच्छाङि पु अ कच्छाङि प इति जातं मेलने। इदानीम् उपपदम् अतिङ् उपपदं कच्छाङि इति उपपदम् अति समर्थेन सह समस्यते। प इति समर्थः समासे सुपो धातु सुब्लुकि कच्छप। इदानीं जातिवाचकः वर्तते अयम् अतः जातेरस्त्री इत्यनेन ङीषि अनुबन्धलोपे कच्छप इ बसंज्ञायां यस्येति च इति अकारलोपे कच्छप इ। इदानीं सुबुत्पत्तौ हलङादिलोपे कच्छपि इति सुलोपे कच्छपि इति रूपम्। अत्रापि पश्यतु अतिङ् ग्रहणं नास्ति चेत् सुबन्तं सुबन्तेन सह समस्यते इति अर्थः। तदानीं कच्छाङि इति सुबन्तं प इति सुबन्तेन सह इति वक्तव्यं। तर्हि प इति सुबन्तेन इति चेत् आदौ सु वक्तव्यश्चेत् ततः प्राक् लिङ्गबोधकप्रत्ययः वक्तव्यः। लिङ्गबोधकप्रत्ययः प्रकृते प इत्यत्र टाप् एव भवितुमर्हति न तु जातेरस्त्री इति ङेष्। कुतः इत्युक्ते कच्छप इति सम्पूर्णशब्दः जातिवाचकः भवति न तु कच्छपङि प इति शब्दः जातिवाचकः न भवति। अतः ङीष् प्रत्ययः अत्र न प्राप्नोति। टापि कच्छङि पा सु सुपो धातु इति सुब्लुकि कच्छपा इति जातम्। इदानीं जातेरस्त्री इति सूत्रं न प्रवर्तते। कुतः इति चेत् कच्छपा इति आदन्तमस्ति। ह्रस्व अकारान्ते एव जातेरस्त्री इति सूत्रं प्रवर्तते। अतः उपपदमतिङ् इति सूत्रे अतिङ् इति वक्तव्यम्। अतिङ् इति उच्यते चेत् तेन सुप् अत्र नानुवर्तते इति ज्ञाप्यते। तेन गतिकारक उपपदं समर्थेन सह समस्यते। प्रकृते कच्छाङि इति उपपदं प इति समर्थेन सह समस्यते। समासे सुब्लुकि कच्छप इति जातम्। इदानीं कच्छप इति विशिष्टात् शब्दात् जातिः बोध्यते। अतः जातेर्स्त्री विषयातयोपधात् इति सूत्रेण ङीषि अनुबन्धलोपे कच्छपि इति रूपं सिद्ध्यति। ग्रहकार्यं
उपपदसंज्ञाविधायकं सूत्रं किम्? द्वितीयः प्रश्नः उपपदमतिङ् इति सूत्रेण किं विधीयते? तृतीयः प्रश्नः व्याघ्री इति रूपं साधयत। चतुर्थः प्रश्नः कुम्भकारः इत्यत्र लौकिकविग्रहवाक्यं प्रदर्श्य अलौकिकविग्रहवाक्यं च प्रदर्शयेत। मुनित्रयं नमस्कृत्य तदुक्तेः भाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्य